रजननिते नमः कांचि संवासी भूतेश भावानुकूले भवार्णो निधेर्भीत भीतान् समुत्तारयन्ति सदैकां रसालस्य मूले वसन्ति तपस्यन्ति चित्तोद्भवाराति चित्तस्य शान्तेः प्रदात्री सुगात्री विनेत्री सुरारातिवर्गस्य दात्री मोक्षोर्जनस्यापवर्गस्य सर्गस्य भावस्य संहार कार्यस्य कर्त्री विधात्रादिगीर्वाणवर्गस्य रक्षा भवित्री स्वपादाम्बुजाराधना सत्तचित्तस्य दौर्गत्य हन्त्री भवत्येव देवीति नैरन्तरेणान्तरे भावयन्तं नमस्यन्तमन्ते वसन्तम् महादेवी कामाक्षि सत्कर्मणां साक्षिणी त्वं सदा वर्तसे भर्तृसेवा रतानां सतीनां भवत्येव प्राथम्यमापद्यसे यस्मरे त्वां सदारुण्यभासा विभान्तिं धृतं हृद्य भावाञ्चिता भारती तस्य चास्याद्विनिर्याति चित्रं किमत्रेति सम्भावयन्तम् मुदा मां विलोक्यावितुं सेवितुं त्वां महाभाग्यमाधातुमभ्यर्थये वाराणस्यस्य स्कन्दस्य चाम्बे अखिलाम्बे मदम्बे नमस्ते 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 नमः सकलजननिते नमः कांचि संवासी भूतेश भावानुकूले भवार्णो निधेर्भीत भीतान् समुत्तारयन्ति सदैकां रसालस्य मूले वसन्ति तपस्यन्ति चित्तोद्भवाराति चित्तस्य शान्तेः प्रदात्री सुगात्री विनेत्री सुरारातिवर्गस्य दात्री मोक्षोर्जनस्यापवर्गस्य सर्गस्य भावस्य संहार कार्यस्य कर्त्री विधात्रादिगीर्वाणवर्गस्य रक्षा भवित्री स्वपादाम्बुजाराधना सत्तचित्तस्य दौर्गत्य हन्त्री भवत्येव देवीति नैरन्तरेणान्तरे भावयन्तं नमस्यन्तमन्ते वसन्तम् महादेवी कामाक्षि सत्कर्मणां साक्षिणी त्वं सदा वर्तसे भर्तृसेवा रतानां सतीनां भवत्येव प्राथम्यमापद्यसे यस्मरे त्वां सदारुण्यभासा विभान्तिं धृतं हृद्य भावाञ्चिता भारती तस्य चास्याद्विनिर्याति चित्रं किमत्रेति सम्भावयन्तम् मुदा मां विलोक्यावितुं सेवितुं त्वां महाभाग्यमाधातुमभ्यर्थये वाराणस्यस्य स्कन्दस्य चाम्बे अखिलाम्बे मदम्बे नमस्ते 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 नमः